दशरथकृतं शनिस्तोत्रम् प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन सरितः सागरा यावच्चन्द्रार्कमेदिनी याचितं तु महासौरे नन्यमिक्षाम्यहम् एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा पुनरेवाब्रवीत्तुष्टो वरं वरमसुव्रत नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नमः पुष्कलगात्राय स्थूलरोम्डेऽथ वै नमः नमो दीर्घाय शुष्काय कालदंष्ट्र नमोऽस्तु ते नमस्ते कोटराक्षाय दुर्निरीक्ष्याय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च अधोदृष्टेः नमस्तेस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात् देवासुरमनुष्यांश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः प्रसाद कुरु मे सौरे वरदो भव भास्करे एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः प्रसन्नो यदि मे सौरे वरं देहि ममेप्सितम् अद्य प्रभृति पिङ्गाक्ष पीडा देया न कस्यचित् राहुं चतुर्भुजं चर्म शूलखड्गवराङ्गिनं कृष्णाम्बरधरं नीलं कृष्णगन्धानुलेपनं गोमेधिकविभूषं च विचित्रमकुटं फणिं कृष्णसिंहरथारूढं मेरुं चैवाप्रदक्षिणं प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैङ्घिकेयं करालास्यं भक्तानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिका सूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजाङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाढ्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाणङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः रारोग्यमात्मविजयं
च हि तत्प्रसादात्। ॐ राहवे नमः। धूम्रवर्णं ध्वजाकारं द्विभुजं वरदाङ्गदं चित्राम्बरधरं केतुं चित्रगन्धानुलेपनं वैडूर्याभरणं चैव वैडूर्यमुकुटं फणिं चित्रं कफाधिकरसं मेरुं चैवाप्रदक्षिणं केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा देवं ध्वजाकारं ग्रहेश्वरं। चित्रवर्णः शिरः पातु फालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महोग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। ॐ केतवे नमः। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन सरितः सागरा यावच्चन्द्रार्कमेदिनी याचितं तु महासौरे नन्यमिक्षाम्यहम् एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा पुनरेवाब्रवीत्तुष्टो वरं वरमसुव्रत नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः नमो दीर्घाय शुष्काय कालदंष्ट्र नमोऽस्तु ते नमस्ते कोटराक्षाय दुर्निरीक्ष्याय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च अधोदृष्टेः नमस्तेस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात् देवासुरमनुष्यांश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः प्रसाद कुरु मे सौरे वरदो भव भास्करे एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः प्रसन्नो यदि मे सौरे वरं देहि ममेप्सितम् अद्य प्रभृति पिङ्गाक्ष पीडा देया न कस्यचित् राहुं चतुर्भुजं चर्म शूलखड्गवराङ्गिनं कृष्णाम्बरधरं नीलं कृष्णगन्धानुलेपनं गोमेधिकविभूषं च
विचित्रमकुटं फणिं कृष्णसिंहरथारूढं मेरुं चैवाप्रदक्षिणं प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैङ्घिकेयं करालास्यं भक्तानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिका सूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजाङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाढ्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः रारोग्यमात्मविजयं च हि तत्प्रसादात्। ॐ राहवे नमः। धूम्रवर्णं ध्वजाकारं द्विभुजं वरदाङ्गदं चित्राम्बरधरं केतुं चित्रगन्धानुलेपनं वैडूर्याभरणं चैव वैडूर्यमुकुटं फणिं चित्रं कफाधिकरसं मेरुं चैवाप्रदक्षिणं केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा देवं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु फालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महोग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। ॐ केतवे नमः। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन सरितः सागरा यावच्चन्द्रार्कमेदिनी याचितं तु महासौरे नन्यमिक्षाम्यहम् एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा पुनरेवाब्रवीत्तुष्टो वरं वरमसुव्रत नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः नमो दीर्घाय शुष्काय कालदंष्ट्र नमोऽस्तु ते नमस्ते कोटराक्षाय दुर्निरीक्ष्याय वै नमः
नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च अधोदृष्टेः नमस्तेस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात् देवासुरमनुष्यांश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः प्रसाद कुरु मे सौरे वरदो भव भास्करे एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः प्रसन्नो यदि मे सौरे वरं देहि ममेप्सितम् अद्य प्रभृति पिङ्गाक्ष पीडा देया न कस्यचित् राहुं चतुर्भुजं चर्म शूलखड्गवराङ्गिनं कृष्णाम्बरधरं नीलं कृष्णगन्धानुलेपनं गोमेधिकविभूषं च विचित्रमकुटं फणिं कृष्णसिंहरथारूढं मेरुं चैवाप्रदक्षिणं प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैङ्घिकेयं करालास्यं भक्तानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिका सूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजाङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाढ्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाणङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः रारोग्यमात्मविजयं च हि तत्प्रसादात् ॐ राहवे नमः धूम्रवर्णं ध्वजाकारं द्विभुजं वरदाङ्गदं चित्राम्बरधरं केतुं चित्रगन्धानुलेपनं वैडूर्याभरणं चैव वैडूर्यमुकुटं फणिं चित्रं कफाधिकरसं मेरुं चैवाप्रदक्षिणं केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा देवं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु फालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महोग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः
सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। ॐ केतवे नमः। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन सरितः सागरा यावच्चन्द्रार्कमेदिनी याचितं तु महासौरे नन्यमिक्षाम्यहम् एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा पुनरेवाब्रवीत्तुष्टो वरं वरमसुव्रत नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नमः पुष्कलगात्राय स्थूलरोम्डेऽथ वै नमः नमो दीर्घाय शुष्काय कालदंष्ट्र नमोऽस्तु ते नमस्ते कोटराक्षाय दुर्निरीक्ष्याय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च अधोदृष्टेः नमस्तेस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात् देवासुरमनुष्यांश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः प्रसाद कुरु मे सौरे वरदो भव भास्करे एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः प्रसन्नो यदि मे सौरे वरं देहि ममेप्सितम् अद्य प्रभृति पिङ्गाक्ष पीडा देया न कस्यचित् राहुं चतुर्भुजं चर्म शूलखड्गवराङ्गिनं कृष्णाम्बरधरं नीलं कृष्णगन्धानुलेपनं गोमेधिकविभूषं च विचित्रमकुटं फणिं कृष्णसिंहरथारूढं मेरुं चैवाप्रदक्षिणं प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैङ्घिकेयं करालास्यं भक्तानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिका सूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजाङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाढ्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाङ्गानि मे पातु नीलचन्दनभूषणः
राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः रारोग्यमात्मविजयं च हि तत्प्रसादात्। ॐ राहवे नमः। धूम्रवर्णं ध्वजाकारं द्विभुजं वरदाङ्गदं चित्राम्बरधरं केतुं चित्रगन्धानुलेपनं वैडूर्याभरणं चैव वैडूर्यमुकुटं फणिं चित्रं कफाधिकरसं मेरुं चैवाप्रदक्षिणं केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा देवं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु फालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महोग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। ॐ केतवे नमः। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन सरितः सागरा यावच्चन्द्रार्कमेदिनी याचितं तु महासौरे नन्यमिक्षाम्यहम् एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा पुनरेवाब्रवीत्तुष्टो वरं वरमसुव्रत नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः नमो दीर्घाय शुष्काय कालदंष्ट्र नमोऽस्तु ते नमस्ते कोटराक्षाय दुर्निरीक्ष्याय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च अधोदृष्टेः नमस्तेस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात् देवासुरमनुष्यांश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः प्रसाद कुरु मे सौरे वरदो भव भास्करे एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः प्रसन्नो यदि मे सौरे वरं देहि ममेप्सितम् अद्य प्रभृति पिङ्गाक्ष पीडा देया न कस्यचित्
राहुं चतुर्भुजं चर्म शूलखड्गवराङ्गिनं कृष्णाम्बरधरं नीलं कृष्णगन्धानुलेपनं गोमेधिकविभूषं च विचित्रमकुटं फणिं कृष्णसिंहरथारूढं मेरुं चैवाप्रदक्षिणं प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैङ्घिकेयं करालास्यं भक्तानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिका सूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजाङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाढ्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः रारोग्यमात्मविजयं च हि तत्प्रसादात्। ॐ राहवे नमः। धूम्रवर्णं ध्वजाकारं द्विभुजं वरदाङ्गदं चित्राम्बरधरं केतुं चित्रगन्धानुलेपनं वैडूर्याभरणं चैव वैडूर्यमुकुटं फणिं चित्रं कफाधिकरसं मेरुं चैवाप्रदक्षिणं केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा देवं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु फालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महोग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। ॐ केतवे नमः।